कडभाने आहे. मी स्टँडर्ड 6 मध्ये शिकत आहे. ओम श्री परमात्मने नमः. अथ पंचमोऽध्यायः. श्री अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्. श्रीभगवानुवाच संन्यासः कर्मयोगस्य निःश्रेयसकरावृभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. येऽयत्स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यग् उभयोर्विन्दते फलम्. यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति. संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः. योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः. सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते. नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्. पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि. इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिमांसः. कायेन मनसा बुद्ध्या केवलै इन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये. युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्. अयुक्तः कामकारेण फले सक्तो निबध्यते. सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी. नवद्वारे पुरे देहि नैव कुर्वन् न कारयन्. न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः. न कर्मफलं संयोगं स्वभावतो प्रवर्तते. नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः. अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः. ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषां दिव्यज्ञानं प्रकाशयति तत्परं. तद्बुद्धयस्तदात्मानः तन्निष्ठास्तः परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषा. विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पण्डिताः समदर्शिनः. इहैव तर्जितः सर्गः येषां साम्ये स्थितः मनः. निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि स्थिताः. न प्रविश्येन्द्रियं प्राप्य नोद्विजे प्राप्य चाप्रियं. स्थिरबुद्धिरसम्मूढ ब्रह्मविद् ब्रह्मणि स्थितः. बाह्यस्पर्शेषु सक्तात्मा विन्दत्यात्मनि यत्सुखं. स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते
सुखमक्षयमश्नुते